येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवती शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। इदानीं सूत्रकारः एवं चिन्तयति किमिति। अत्र अनुबन्धाः कृताः वर्तन्ते खलु शास्त्रे। अनुबन्धाः किमर्थं क्रियन्ते? कार्यार्थम्। उदाहरणार्थम् अण् इत्यत्र नकारः अनुबन्धः इत्संज्ञकः। तस्य किं प्रयोजनम्? वृद्धिः प्रयोजनं। नित्वात् वृद्धिः प्रयोजनं। इत् क्रियते तस्यापि वृद्धिः प्रयोजनं। स्वरे अपि कश्चन तस्य उपयोगः वर्तते। एवं कृत्वा तत्र अनुबन्धानाम् आसञ्जनं करोति प्रत्ययेषु धातुषु। एवमस्ति वा आगमेषु च। एवं स्थिते क्वचित् एवं चिन्तयति, लोके चित्वा हित्वा नीत्वा इत्यादयः शब्दाः दृश्यन्ते। यत्र त्वा इति प्रत्ययभागस्तावत् समानः वर्तते, त्वा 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 इति। एवं वा? धातुभागस्तु भिद्यते। धातुभागः नाम चि हि नि इति एते तावत् भिद्यन्ते, परन्तु त्वा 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 इति समानः वर्तते। एवं वा? अतः सूत्रकारः किं चिन्तयति? त्वा इति समानः यदा यदा त्वा इति वर्तते तत्र गुणाभावस्तु दृश्यते। अतः सर्वत्र गुणाभावं दृष्ट्वा त्वा इति प्रत्यये ककारम् इत्संज्ञकम् आसञ्जयति। एवं वा? त्वा इत्यत्र ककारस्य आसञ्जनेन ककारः अनुबन्धरूपेण यदा कल्प्यते तदा धातुभागे गुणाभावं साधयितुं शक्नुमः इति कृत्वा सूत्रकारः एवं करोति। त्वा इत्यत्र क्त्वा इति सूत्रं करोति। क्त्वा प्रत्ययं कितं करोति। एवमस्ति। सर्वत्र गुणाभावं दृष्ट्वा सूत्रकारः त्वा इति प्रत्ययं कल्पयति। अत्रैव यदा त्वा इति प्रयोगः भवति तत्रैव क्वचित् रुदित्वा रोदित्वा इति यदा अयं त्वा प्रत्ययः इकारेण सह भवति तदा क्वचित् रुदित्वा रोदित्वा इति न भवति, रुदविदं शुक्रे भवतु। क्वचित् गुणं च दर्शयति, गुणं च पश्यति लोके। लिखित्वा लेखित्वा इति स्यात्, रुदित्वा इति न। लिखित्वा लेखित्वा इति रूपं दृष्ट्वा सूत्रकारः किं चिन्तयति? त्वा प्रत्यये कृते अपि त्वा प्रत्ययः यदा कित् भवति तदा अपि क्वचित् गुणं पश्यति लोके। लिखित्वा लेखित्वा इति स्यात्, रुदित्वा रोदित्वा इति न, लिखित्वा लेखित्वा इति स्यात्। तं दृष्ट्वा किं चिन्तयति? क्वचित् त्वा प्रत्यये कृते अपि गुणः अस्ति इति। किं करणीयम् इदानीं? सूत्रकारः इदानीं चिन्तयति, यदि अहं प्रत्ययम् अकितं करोमि तदा चित्वादिषु दोषः। यदि क्त्वा प्रत्ययः कित् नास्ति, यथा लेखित्वा इत्यादिषु, तर्हि किं करणीयं? क्त्वा प्रत्ययम् अकितं करणीयम्। अकित् क्रियते यदि क्त्वा, तदा चित्वा इत्यस्य स्थाने चेत्वा, नीत्वा इत्यस्य स्थाने नेत्वा इति एवं स्यात्। यदि कित् न क्रियते तर्हि लेखित्वा इति रूपं न स्यात्। किमिदानीं करणीयम्? क्वचित् त्वा प्रत्यये कित् कार्यं न भवति इति वक्तव्यम्। इत्युक्ते त्वा प्रत्ययः भवति परन्तु तत्र कित् कार्यं न भवति।
कित्प्रयुक्तं कार्यं न भवति इति एवं करणीयम् इत्युक्ते तत्र कितम् अकितं करणीयम् इति। कित् प्रत्ययः यदस्ति सः अकित् भवति इति वक्तव्यं। तदिदानीं तत्र प्रकरणरूपेण भवति। अस्मिन् इदानीम् इदं नूतनं प्रकरणमारभ्यते यत्र क्त्वा प्रत्ययः कित् नास्ति इति उच्यते। कुत्र कुत्र कित् न भवति इति अत्र पश्यामः। क्त्वा प्रत्ययः वर्तते। क्त्वा प्रत्ययः यः अस्ति सः अकित् भवति इति वक्तव्यं। कुत्र? सर्वत्र वा इति न, सर्वत्र न। कुत्र तर्हि? नक्त्वा सेट् इति एकं सूत्रं वर्तते। यदा क्त्वा प्रत्ययः इडागमेन सहितः वर्तते तदा कित् न भवति इति वक्तव्यम्। उदाहरणं यच्छन्ति वा? उदाहरणमेकं प्रदर्शयन्तु। क्त्वा प्रत्ययः यदा इडागमो भवति, इडागमेन सह भवति, तदा तस्य कित्वं नष्टं भवति, तत्र कित्प्रयुक्तं कार्यं न भवति। उदाहरणमेकं यच्छन्तु कृपया। क्त्वा प्रत्ययः यदा इडागमेन सहितः भवति तदा कित् न भवति। सेट् धातुं नाम यदा धातुः इडा सह भवति नाम सेट्, यः कश्चित् सेट् धातुः गुणभाक् गुणं भजते, तादृशमेकं धातुं पश्यन्तु। अस्ति वा तादृशः धातुः? अस्ति वा? स्मर्यते वा? दिवधातुर्वर्तते। दिवधातुः सेट् अस्ति, एवं वा? दिवधातोः क्त्वा प्रत्यये कृते इडागमश्च भवति, तदानीं न क्त्वा सेट्। सेट् यदा क्त्वा प्रत्ययः भवति नाम इडा सह यदा भवति तदा क्त्वा प्रत्ययः कित् नास्ति इति उच्यते। तेन किं भवति? दिवित्वा इति न भवति, अपितु देवित्वा इति भवति। वृतुवर्तने इति धातुः, वृत् इति धातुः, तस्य इडागमे कृते वर्तित्वा इति भवति, नो चेत् वृत्तित्वा इति स्यात्। श्री इड त्वा उदाहरण फॉर द नक्त्वा सेट श्री धातु शिव धातु सेवित्वा सेवित्वा देवित्वा साधु। एवमेव द्वितीयमेकं सूत्रं वर्तते रलो विपधात् हलादेः संश्च इति एकं सूत्रम्। रलो विपधात् हलादेः संश्च इति। रलः इत्युक्ते रलन्तं, रल् प्रत्याहारः अन्ते यस्य, अपि च हलादिः धातुः स्यात्, धातुः हलादिश्च स्यात्, क्षम्यताम्, धातुः हलादिश्च स्यात्, तदा किं भवति? इकारः उकारः उपधायां च स्यात्। रलन्तः हलादिः इकारोकार उपधः तादृशः यः धातुः भवति तस्मात् परः इडादिः क्त्वा प्रत्ययः किं भवति? विकल्पेन कित् भवति इति सूत्रम्। रलोपपथात् धलादेः संश्च इति तत्र सूत्रम्। तत्र उदाहरणं लिखित्वा लेखित्वा इति उदाहरणद्वयम् एवं वर्तते। एवं च क्त्वा प्रत्ययः अग्रे नक्त्वा सेट् इति सूत्रेण अकित् भवति, एवमेव रलोपपथात् धलादेः संश्च इति सूत्रेण विकल्पेन अकित् भवति। एवं स्थिते इदं सूत्रं पुरस्तात् आरभ्यते। किमिदं सूत्रम्? मृड मृद गुध कुश क्लिश वदवसः क्त्वा इति एकं सूत्रम्। मृड मृद गुध कुश क्लिश वदवसः क्त्वा सप्तमं सूत्रं, द्वितीयपादस्य सप्तमं सूत्रम्। अत्र पदविभागः कथं भवति? मृड इत्यारभ्य वसः पर्यन्तम् एकं पदं, तत्र मूर्धन्य षकार
मृड मृद गुद कुश कुश मूर्धन्यषकारो वा तथा दृष्टः वा? पुस्तके तथा मूर्धन्यषकारः अस्ति। सत्यं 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 तथा साधु साधु टङ्कणे दोषः सत्यं मूर्धन्यषकारः अत्र तादृशः मुद्रितः भवतु। मृड मृद गुध कुश क्लिश वदवसः इति पञ्चमीविभक्तिः एकवचनम्। एतेभ्यः उत्तरस्य क्त्वा यदस्ति सः किं भवति? उपरिष्टात् किम् अनुवर्तते? कित् इति अनुवर्तते। असंयोगात् लिट् कित् इति अनुवर्तते। किं भवति इदानीं? मृड मृद गुध कुश क्लिश वद वस इत्येतेभ्यः परः त्वा प्रत्ययः किद् भवति इति सूत्रार्थः। अरे त्वा प्रत्ययः किदेव अस्ति खलु, तस्य उपदेशः एव उपदेशावस्थायामेव किदेव कृतः। किमर्थं पुनः किद्भावः विधीयते इति चेत् अग्रे तत्र नक्त्वा सेट् रलो विपधात् धलादेः संश्च इत्येताभ्यां सूत्राभ्याम् अकित् विधीयते अथवा विधास्यते अग्रे। तस्य अयं पुरस्ताद् अपकर्षः क्रियते। अवगतं वा? मृडादयः ये धातवः सन्ति ते सेट् धातवः, अतः एतेभ्यः उत्तरस्य त्वा प्रत्ययः अकित् भविष्यति अग्रे नक्त्वा सेट् इति अथवा रलो विपधात् धलादेः संश्च इति सूत्रेण। अतः तस्य पुरस्तादेव अपवादत्वं विधीयते, न पुरस्तादेव अपकर्षः क्रियते। एभ्यः तावत् त्वा प्रत्ययः सदा किदेव भवति इति। अवगतं वा? आम्। नक्त्वा सेट् इति कित्वप्रतिषेधं वक्ष्यति, तस्य अयं पुरस्तात् अपकर्षः इति। अवगतम्? अस्मिन्नेव सूत्रे गुध कुश, क्षम्यतां तत्र टङ्कणे बहुवारं दोषः मुद्रितः। गुध कुश क्लिश इति एतेषां धातूनां तावत् रलो विपधात् धलादेः संश्च इति विकल्पे प्राप्ते नित्यार्थं वचनं। मृड मृद अन्यत् मृड मृद इति एताभ्यां तावत् किमस्ति अथवा वदवसः नित्यं कित्वं प्राप्नोति स्म। तेभ्यः नक्त्वा सेट् इति प्राप्ते नित्ये कित्वे इदं वचनम्। एतेषां तावत् रलो विपधात् इति विकल्पे प्राप्ते नित्यार्थं वचनम्। इदानीम् उदाहरणानि पश्यामः अथवा विभागं कुर्मश्चेत् मृड मृद वद वस इत्येतेभ्यः नक्त्वा सेट् इति प्राप्ते वचनं। गुध कुश क्लिश इत्येतेभ्यस्तावत् रलो विपधात् धलादेः संश्च इति विकल्पेन कित्वे प्राप्ते वचनम्। एवं धातूनां विभागः। अस्तु, अग्रे उदाहरणानि पश्यामः। मृड धातोः क्त्वा प्रत्यये कृते मृडित्वा इति रूपम्। किमपि तत्र कार्यं नास्ति। मृद धातोः पुनः टङ्कने दोषः। मृड धातोः मृडित्वा, मृद धातोः मृदित्वा, गुध धातोः गुधित्वा, कुश धातोः कुशित्वा, क्लिश धातोः क्लिशित्वा, वद धातोः उदित्वा इति रूपम्। अत्र सम्प्रसारणं प्रयोजनम्। एतेषु मृडादारभ्य क्लिशपर्यन्तं गुणाभावः प्रयोजनं। वदधातुविषये तावत् गुणभाग किमपि नास्ति, इकारः उकारो वा नास्ति, अतः सम्प्रसारणम् अत्र प्रयोजनं। सम्प्रसारणं वदधातोः कस्मात् भवति? सम्प्रसारणं कस्मात् साधु। एतेन वदधातोः सम्प्रसारणे कृते उदित्वा इति रूपम्, एवं वसधातोः उषित्वा इति रूपम्। शासि वसि घसीनाञ्च इत्यस्मात् सूत्रात् तत्र षत्वं भवति उषित्वा इत्यत्र। यतोहि अयं सकारः प्रत्ययस्य अवयवः नास्ति, आदिष्टोऽपि नास्ति, अतः शासि वसि घसीनाञ्च इति सम्प्रसारणे कृते उत्तरभागस्य सकारस्य मूर्धन्यादेशः उषित्वा इति। अवगतं वा?
एतेन इदं सूत्रं परिसमाप्तं भवति। अस्यैव अग्रे प्रपञ्चः क्रियते। रुदविदमुषग्रहि स्वपि प्रच्छः संश्च इति। अत्र सन्धातोः सन् प्रत्ययस्य तत्र आयोजितं नाम सन् प्रत्ययोपि आयोजितः वर्तते। पूर्वस्मात् सूत्रात् क्त्वा इति अनुवर्तते, चकारेण तस्यैव अनुवृत्तिः स्वीक्रियते। रुदविदमुषग्रहि स्वपि प्रच्छः इति एतेभ्यः किं भवति? सञ्च कित् भवति। सञ्च कित् भवति इत्युक्ते को अर्थः? सन् प्रत्ययेन सह क्त्वा अपि इत्यर्थः। अनुवृत्तिः क्त्वा इत्यस्य कित् इत्यस्य च वर्तते। रुदविदमुषग्रहि स्वपि प्रच्छः परस्य सन् प्रत्ययस्य चकारात् क्त्वा प्रत्ययस्य च कित्वं विधीयते। अत्र सन् प्रत्ययः कस्मात् भवति? धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यस्मात् सूत्रात् सन् प्रत्ययः विधीयते। इदानीं त्वासनोः परस्परम् आर्थसम्बन्धः नास्ति, एवं वा? अर्थकृतः सम्बन्धः नास्ति। क्त्वा प्रत्ययः कस्मिन् अर्थे विधीयते? समानकर्तृकयोः पूर्वकाले। यदा एकः कर्ता कार्यद्वयं करोति तत्र पूर्वकालिका या क्रिया वर्तते तत्र क्त्वा प्रत्ययो भवति। एवं वा? पठित्वा ब्रवीति, भुक्त्वा व्रजति इति तत्र यत्र क्रियाद्वयम् एकः एव कर्ता करोति तत्र पूर्वकालिका या क्रिया वर्तते तत्र क्त्वा प्रत्ययः। सन् प्रत्ययः कस्मिन् अर्थे? इच्छायाम् अर्थे। क्रियां कर्तुं यदा इच्छति तदा तत्र सन् प्रत्ययः भवति। यद्यपि अत्र आर्थः सम्बन्धः नास्ति, त्वासनोः परस्परम् आर्थसम्बन्धः नास्ति, परन्तु तत्र तथापि प्रकरणे अस्मिन् त्वाप्रत्ययेन सह सन् प्रत्ययमपि कितं करोति। तत्र कार्यम् इष्यते, कित् कार्यम् इष्यते। त्वाप्रत्यये सन् प्रत्यये च परे कित् कार्याणि इष्टानि सन्ति, अतः क्त्वाप्रत्ययेन सह सनम् अपि कितं करोति सूत्रकारः। गुणाभावः सम्प्रसारणादीनां सिद्ध्यर्थं सहैव पाठः क्रियते। रुदविदमुषग्रहि स्वपि प्रच्छ इत्येतेभ्यः सन् च क्त्वा च कितौ भवतः इति वृत्तिः। एतेभ्यः धातुभ्यः परस्य सन् प्रत्ययः कित् भवति, एवं क्त्वा प्रत्ययोपि कित् भवति। उदाहरणं रुदविदमुष एतेषां तावत् क्त्वा प्रत्यये रलो विपथा दलादेः संश्च इति सूत्रेण विकल्पे प्राप्ते नित्यार्थं वचनं। ग्रहधातुः तावत् विध्यर्थम् इत्युक्ते नक्त्वा सेट् इति नित्ये प्रतिषेधे प्राप्ते विध्यर्थम्। स्वपि पृच्छोः सन्नर्थम्। क्त्वा प्रत्ययः तावत् किदेव भवति, यतोहि स्वपधातुः अनिट् वर्तते, एवं वा? पृच्छधातुरपि अनिडेव वर्तते। इत्युक्ते नक्त्वा सेट् इति सूत्रं स्वपधातुविषये पृच्छधातुविषये न प्रवर्तते। इत्युक्ते क्त्वा प्रत्ययः स्वपधातोः परः क्त्वा प्रत्ययः किदेव भवति, नक्त्वा सेट् इति सूत्रं तत्र न प्रवर्तते। तर्हि अत्र किमर्थं पठितम् इति चेत् सन्नर्थं पठितम्। सन् प्रत्ययः कित् स्यात् इत्येवम् अर्थम्। अवगतं वा? रुदविदमुषीणां तावत् रलो विपथात् इति विकल्पे प्राप्ते वचनं। ग्रहधातुः तावत् नक्त्वा सेट् इति प्राप्ते वचनं विध्यर्थम्। स्वविपृच्छोस्तावत् सन्नर्थं ग्रहणं किदेव हि क्त्वा इति। क्त्वा प्रत्ययस्तु किदेव भवति, तत्र निषेधकं सूत्रं किमपि नास्ति। उदाहरणानि। रुदधातोः किं भवति रूपं? क्त्वा प्रत्यये रुदित्वा सन् प्रत्यये रुरुदिशति इति। विदधातोः
विदित्वा विविदिशति मुषधातोः मुषित्वा मुमुषिषति इति रूपम् ग्रहधातोः गृहीत्वा जिघृक्षति इति रूपम् स्वपधातोः सुप्त्वा सुसुप्सति इति रूपम् प्रच्छधातोः पृष्ट्वा पिपृच्छिषति इति रूपम् उदाहरणानि पश्यामः ऋतुधातोः रुदिर् अश्रुविमोचने इति धातुः अस्मात् रोदितुमिच्छति इति सन् किं भवति रूपम् ऋतुधातोः सन् धातोः क्रमणसमानकादिच्छायां वा इत्यनेन सूत्रेण तत्र सन् विधीयते तदनन्तरं किं भवति संयङ्गोः अनेन सूत्रेण युक्तम् आदौ तावत् इडागमं कल्पयन्तु आर्धातुकस्य इट् बलादेः इति सूत्रेण इडागमो भवति रुद् इट् सन् इति स्थितिः अनन्तरं किं भवति संयङ्गोः इति द्वित्वं रुद् रुद् इ सन् इति स्थितिः अभ्यासकार्याणि किं भवन्ति अत्र हलादिशेषः हलादिशेषः साधु रु रुद् इ सन् इति स्थितिः इदानीं रलोपिपथात् धलादेः संश्च इति सूत्रेण ऋतुधातुविषये इडादिसन् किं भवति विकल्पेन किद् भवति इति प्राप्ते नित्यं किद् भवति इति इदं सूत्रम् रुदविद इति नित्यं किद् भवति तेन उपधायाः गुणो न भवति उपधायाः रु इत्यस्य स्थाने रु इति उपधायाः उकारस्य गुणो न भवति रुरुद् इ सन् इति स्थितिः रुरुदिस् रुरुदिश इति रुरुदिश इति क्षम्यताम् आदेशप्रत्ययो इति षत्वं रुरुदिश इति सन्नन्तधातुः सनाद्यन्ताधातवः इति अस्मात् परः किं भवति शप् और फिर तत् टप् तिप् कर्तरि शप् रुरुदिशति एवं विविदिशति विविदिशति इत्यस्य कः अर्थः रोना चाहता है रुरुदिशति इत्यस्य तु रोदितुमिच्छति वक्तुम् इच्छति वक्तुम् इच्छति न विविदिशति विदधातुः ज्ञातुमिच्छति ज्ञातुमिच्छति इति विविदिशति मुषस्तेज इति मोषितुमिच्छति चौर्यं कर्तुमिच्छति इति मूषिष्यति इति मूषकः इति अस्मादेव धातोः मूष इति धातोः स्तेयं करोति इति मूषकः चोरयति इति रात्रौ करति खलु मूषकः एवं जिघृक्षति इति ग्रहधातोः रूपमिदं ग्रहधातोः क्त्वा प्रत्यये किं भवति रूपं गृहीत्वा गृहीत्वा इति तत्र ईकारः दीर्घः श्रूयते कस्मात् गृहीत्वा हलः वो संप्रसार हलः न न न न तथा न संप्रसारणं रेफस्य भवति इकारः दीर्घः श्रूयते गृहीत्वा इति हलः से ही होता ना जो हाँ हलः से ही तो होता ना बड़ा ही न न तत्र इडागमः दीर्घः क्रियते इटः दीर्घो भवति ग्रहो लिटि दीर्घः अनेन सूत्रेण ग्रहो अलिटि दीर्घः लिट् भिन्नेषु परेषु आर्धातकेषु इतः दीर्घत्वं भवति ग्रह उत्तरस्य गृहीत्वा इति रूपं तत्र भवतु ग्रहधातोः ग्रहग्रहणे इति धातोः गृहीतुमिच्छति इति सन् प्रत्ययो भवति अनन्तरं किं भवति सन् प्रत्यये कृते सनिग्रहगुहोश्च इति सूत्रेण अत्र किं भवति इति निषेधः भवति अत्र अष्टाध्यायीं पश्यन्तु कृपया इट् प्रकरणं कुत्र वर्तते सप्तमाध्यायस्य द्वितीये पाठे आदौ एव इदं सूत्रं वर्तते 12तमं वा 13तमं वा स्यात् तथा सनिग्रहगुहोश्च इति एकं सूत्रं वर्तते 7 to 12 श्रूयकः इति सनिग्रहगुहोश्च सनिग्रहगुहोश्च
अस्मात् सूत्रात् किं विधीयते इति चेत् सनिपरतः ग्रहधातोः गुहधातोश्च किं भवति, इडागमस्य निषेधः भवति। नेट् इति अनुवर्तते। नेट् वशीकृति तितुत्र तत्थस्य सुसरकसेषु च एकाच उपदेशे अनुदात्तात् श्रुकः इति सन्निग्रह गुहोश्च इति क्रमः। तत्र नेट् इति अनुवर्तते। सनिपरतः ग्रहधातोः गुहधातोश्च इट् निषेधो भवति इति सूत्रम्। इन्निषेधः जातः। तदनन्तरं किं जातं, रुदविद इति सूत्रेण सनः कित्वं जातम्। एवं वा? ग्रह सन् इति स्थितिः। अनन्तरं किं भवति, इदानीं कित्वात् सन् प्रत्ययः किदस्ति इति कारणेन सम्प्रसारणं भवति। ग्रहधातोः सम्प्रसारणे कृते रेफस्य ऋकारः, सम्प्रसारणाच्च इति पूर्वरूपं, गृह सन् इति स्थितिः। अग्रे संयङ्गोः इति द्वित्वं। द्वित्वं द्विर्वचनं भवति। गृह गृह सन्। अभ्यासकार्याणि किं भवन्ति अत्र? कुहोश्चुः हलादिः शेषः। साधु। ऋकारस्य अकारादेशो भवति, उरत् इति। उरत् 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 इति अकारादेशे कृते ऋकारस्य ऋवर्णस्य अण् प्रसज्यमानः रपरः सन् भवति इति कृत्वा अर् इति आदेशो भवति। पुनः हलादिशेषे कृते अ इति तिष्ठति। जगृह् सन् इति स्थितिः। तद् हलादिशेषः जगृह् सन् इति कृते हलादिशेषेण रेफस्य लोपे कृते अकारान्तः अभ्यासः इदानीम् अस्ति इति कारणेन सन्यतः इति सूत्रेण इकारादेशो भवति तस्य। सन्यतः इति इकारादेशः। तेन जी गृह सन् इति स्थितिः। इदानीम् अस्य हकारस्य ढकारादेशो भवति, होढः इति। हकारस्य ढकारादेशे कृते अग्रे किं भवति? एकाचो बशोबश्। साधु। एकाचो बशोबश् जषन्तस्य इति गकारस्य घकारादेशो भवति। जिघृढ सन् इति स्थितिः। अग्रे षडोः कहसि। साधु। षडोकस्य इति ढकारस्य ककारादेशः। आदेशप्रत्ययोः जिघृक्षति। साधु। जिघृक्षति इति एवं रूपम्। सुसुप्सति इत्यपि तथैव। स्वपधातोः सम्प्रसारणे कृते स्वप् इति वकारस्य स्थाने सम्प्रसारणे कृते सुप् इति रूपं, सुसुप्सति इति रूपम्। विपृच्छिषति इति अयं धातुः। पृच्छधातुस्तावत् प्रच्छधातुस्तावत् नेड् अस्ति, सेट् नास्ति। अनिट् धातुः। अनिट् धातुः तथापि अत्र सन् प्रत्यये परे इडागमो भवति। किरश्च पञ्चभ्यः इति सूत्रम्। किरश्च पञ्चभ्यः इति सूत्रेण तत्र पुनः इडागमः विधीयते सन् प्रत्यये परे। सन् प्रत्यये परे किरश्च पञ्चभ्यः इति सूत्रेण इडागमो भवति। इडागमे सति इडागमस्य अभावे च सन् प्रत्ययः किद् भवति इति इदं सूत्रम्। सन् प्रत्ययः सेड् वा भवतु अनिट् वा भवतु, अनेन सूत्रेण कित्वं विधीयते सनः। तेन सम्प्रसारणं भवति। पिपृच्छिषति इति रूपम्। प्रष्टुमिच्छति पिपृच्छिषति इति। अवगतं वा? संयतः। सत्यं। ऋकारस्य सम्प्रसारणे कृते उरत् इति अत्वम् अकारादेशः, तस्य लोपः, अनन्तरं सन्यतः इति इकारादेशः। अवगतं वा? आम्। अस्तु। इको झल् ऋतविदमुषगृहिस्विप्रच्छासंश्च इति सूत्रं समाप्तम्। इको झल् इति सूत्रम्। इदं किञ्चित् विलक्षणं सूत्रं वर्तते, पश्यामः। अत्र त्वा इति निवृत्तम्। अस्मिन् सूत्रे त्वा इत्यस्य निवृत्तिर्नास्ति। इकः इति पञ्चमी विभक्तिः, झल् इति वर्तते प्रथमा विभक्तिः।
किं किम् अनुवर्तते, सन् इति अनुवर्तते, कित् इति अनुवर्तते, क्त्वा इति निवृत्तम्। क्त्वा इति तावत् सूत्रद्वये वर्तते क्त्वा प्रत्ययस्य उपयोगः। कुत्र? मृडमृदगुधकुशक्लिशपदवसक्त्वा ऋतविदप्रत्यसंश्च, अनयोः सूत्रयोः क्त्वा कित् भवति, अथवा आभ्यां सूत्राभ्यां क्त्वा कित् भवति। इको झल् इत्यत्र तावत् केवलं सन् कित् भवति। इकः उत्तरस्य झल् सन् कित् स्यात्, एवं वा सूत्रार्थः। इकः इति पञ्चमी विभक्तिः, इकः उत्तरस्य झल् सन् कित् स्यात्। झल् सन् इत्युक्ते जलादिसन्। जलादिसन् इति कथं भवति? अनिड्। पश्यामः। विशेषविशेषणभावः वर्तते खलु। झल् इति एकं पदं, सन् इति अपरं पदम्। अनयोर्मध्ये समानविभक्त्यन्तं पदं झल् इति सन् इति कृत्वा अनयोर्मध्ये विशेषविशेषणभावः सम्बन्धः कल्पनीयः, एवं वा। सन् इति अनुवर्तते, झल् इति तु अत्र पठ्यते साक्षात्। सन् इति अनुवर्तते, झल् इति तु पठ्यते। अनयोः विशेषविशेषणभावसम्बन्धः ख्यापनीयः। कथं, किं विशेषणं किं विशेष्यं? सन् विशेष्य और झल् विशेषण। हाँ, अस्मिन् शास्त्रे विशेषणं विशेष्यस्य अन्तविशेषकं भवति इति नियमः वर्तते, एवं वा। यत्र यत्र विशेषणं भवति तद् विशेषणं विशेष्यस्य कुत्र स्यात्? मतलब पूर्वे भवति। अन्तविशेषकं भवति इति। नाम विशेषणं यदस्ति, उदाहरणार्थम् अच् अङ्गम् इति वर्तते। कथं विशेष्यते अत्र? अङ्गम् अजादि अङ्गम् इति विशेष्यते वा, अजन्तम् अङ्गम् इति विशेष्यते वा? अजन्त इति खलु विशेषणं। विशेषणम् अङ्गस्य पूर्वभागं विशिनष्टि वा अथवा परभागं विशिनष्टि वा? अस्मिन् शास्त्रे येन विशेषणेन विधिर्विधीयते तद्विशेषणं तदन्तस्य इति खलु व्याख्यानं कृतम्। येन विधिस्तदन्तस्य। इदानीं झल् इति विशेषणं सन् इति विशेष्यम् इत्युच्यते। कथं विशेषणीयं? जलन्तः सन् इति वक्तव्यं खलु, येन विधिस्तदन्तस्य इति नियमेन, एवं वा। झल् इति विशेषणं सन् इति विशेष्यं, तर्हि तदन्तस्य विशेषणात् झलन्तस्य सनः कित्वं स्यात् इति खलु सूत्रार्थः करणीयः। झलन्तः सन् सम्भवति वा? सन् प्रत्ययः कीदृशः वर्तते? अजन्तः। साधु अजन्तः। यदा नकारः अनुबन्धलोपे कृते नकारः गच्छति, किम् अवशिष्यते इति चेत् अकारान्तः सन् अवशिष्यते। झलन्तः नास्ति खलु, तर्हि विशेषणं कथं सम्भवति वा? विशेषणं कुत्र भवति? सम्भवे व्यभिचारे च विशेषणं भवति, एवं वा। सम्भवव्यभिचारो नाम अयं व्यवहारः श्रुतः वा पूर्वं? सम्भवे व्यभिचारो न श्रुतः। नाम विशेषणं कुत्र कुत्र भवति इति चेत् यत्र सम्भवति, यत्र च व्यभिचरति तत्रैव विशेषणं भवति। उदाहरणार्थम् अयं दीर्घः वृक्षः अथवा लम्बः वृक्षः इति उच्यते। वृक्षाः अदीर्घाः अपि सन्ति, दीर्घाः अपि सन्ति, एवं वा। लम्बत्वम् अथवा लम्बता वृक्षेषु दृश्यते न च दृश्यते। वृक्षसमुदाये क्वचित् वृक्षाः दीर्घाः अपि सन्ति, क्वचित् ह्रस्वाः अपि सन्ति। तत्र विशेषणं युज्यते, अयं वृक्षः दीर्घः इति। नारिकेलवृक्षः लम्बः वृक्षः इति वक्तुं शक्यते, एवं वा। इदं विशेषणं सम्भवति च व्यभिचरति च वृक्षेषु, एवं वा। अयं बालकः पटुः इत्युक्ते क्वचित् बालकाः अपटवः सन्ति, केचन बालकाः पटवः अपि सन्ति।
अतः अयं पटुः इति वक्तुं शक्यते। श्वेतं दुग्धम् इति वक्तुं शक्यते वा? न शक्यते। कुतः? दुग्धं नित्यं श्वेतं भवति। श्वेतमेव भवति, सदा श्वेतमेव भवति। अतः न व्यभिचरति खलु। श्वेतता दुग्धात् न व्यभिचारः तस्य न दृष्टः। श्वेतत्वस्य श्वेतवर्णस्य दुग्धात् व्यभिचारः न दृष्टः। व्यभिचारो नाम अपायः। न सदा दुग्धं तावत् श्वेतवर्णमेव भवति। रक्तवर्णं, पीतवर्णं, हरितवर्णं नास्ति तस्य। एवं वा? अतः दुग्धं सदा श्वेतं वर्तते इति कारणेन श्वेतं दुग्धम् इति वक्तुं न शक्यते। कुतः इति चेत् अव्यभिचारात्। सम्भवः अस्ति, व्यभिचारः नास्ति। एवमेव शीतः अग्निः इति वक्तुं शक्यते वा? न शक्यते। कुतः? असम्भवः। अग्निः असम्भवः। असम्भवः। एवं सम्भवः अपि भवेत्, व्यभिचारोऽपि भवेत्। अत्र सन् कथं भवति? मतलब कभी इडागम होता है, कभी नहीं होता। नित्यम् अजन्तः अस्ति। हाँ, झलंत एक बार संभव भी हो, झलंत एक बार संभव ना हो, ऐसा अगर स्थिति है सन प्रत्यय का, तो ये सन्नंत, ये विशेषण हो सकता है उसका, है ना। सन प्रत्ययः कदा झल्लन्तः भवति, कदा च अजल्लन्तः भवति। सन प्रत्यय नित्यम् अजन्तः भवति, नित्यम् अजलन्तः भवति। तथा च यत्र सन्नन्तात् आर्धातुकप्रत्ययः भवति, सन्प्रत्ययान्तात् सन्नन्तात् यदा आर्धातुकप्रत्ययः भवति तस्मिंश्च अतो लोपः इति अकारलोपः जायते। सन्प्रत्ययस्य अकारस्य लोपः जायते, तदा झल्लन्तः सन् भवति। तत्र सन् कित् स्यात्? यदि इदं सूत्रं झल्लन्तस्य कित्वं करोति, तदा यदा सन् प्रत्ययः आर्धातुके प्रत्यये परे किं स्यात्? अकारलोपं अकारलोपं वहति, तदा झल्लन्तः सन् भवति। उदाहरणं चिचीषिता, चिचीषितुं, चिचीषितव्यम्। अत्र धातुः चिचीष इति, चिचीष इति अकारान्तः। तदनन्तरम् इडादि तृच् प्रत्ययः। अत्र किं भवति? सन् प्रत्ययस्य अकारस्य लोपः जायते। लोपे कृते किं स्यात्? झल्लन्तः सन्। इदानीं तदा कित्वं स्यात्? झल्लन्तः सन् इकः उत्तरस्य, चिची इति इकः उत्तरस्य किं भवति? झलन्तस्य सनः कित्वं भवति इति। एवं वा? अत्र भवति इदं सूत्रस्य, अत्र प्रवर्तते। चिचीषिता, चिचीषितुं, चिचीषितव्यम् इत्यादिषु कित् स्यात्? यत्र अकारलोपः नास्ति, उदाहरणार्थं चिचीषति, चिचीषतु इत्यादिषु, अत्र सार्वधातुकप्रत्ययः वर्तते। चिचीषति शप् प्रत्ययः। चिचीष इति धातोः यदा शप् इति प्रत्ययः भवति, तस्मिन् प्रत्यये परे अत्र तनः अकारलोपः न जायते। इत्युक्ते झलन्तः नास्ति, अजन्तः एव सन्। तत्र कित्वं न स्यात्। एवं वा? कित्वा भावे किं स्यात् रूपं? चिचेषति इति रूपं स्यात्। चिचेषति, चिचेषतु इति एवं रूपं स्यात्। दोषः। एवं वा? किं करणीयम् इदानीम्? अस्मिन् शास्त्रे तावत् विशेषणं सर्वदा अन्तविशेषकं भवति इति येन विधिस्तदन्तस्य इति सूत्रकारेण नियमः नियमितः वर्तते, नियमः कल्पितः वर्तते। येन विधिः तदन्तस्य इति कृत्वा इदानीम् आदिविशेषणम् इष्यते।
तदादिविशेषणे सति न कश्चित् दोषः झलादिः सन् किद् भवति इति यदा वदामः तदा तु कुत्रापि दोषः नास्ति, परन्तु झलादिः सन् इति वक्तुं न शक्यते। कुतः? येन विधिस्तदन्तस्य इति नियमः वर्तते इति कारणेन। किं करणीयम् इदानीं? झलादिः सन् इति कथं सूत्रार्थः, कथं वा अत्र अयमर्थः कथं सिद्ध्यति इदानीम् इति चेत् न्यासकारः एकम् उपायं वदति। कथं? तदादिविशेषणं दुर्लभम्, अतः वृद्धिर्यस्याचामादिस्तद्वृद्धम् इत्यस्मात् सूत्रात् आदिशब्दम् अनुवर्तयामः। कथं? मण्डूकपृथक्त्या। वृद्धिः यस्य अचाम् आदिः इति सूत्रं वर्तते खलु, तस्मात् सूत्रात् आदिः इति पदम् एकम् अनुवर्तयामः अस्मिन् सूत्रे। तेन सन् झल् आदिः इति अयं झलादिः सन् यदा भवति तदा कित् भवति? ये तो थोड़ा बड़ा अजीब सा है ना कि 1170 वृद्धिर यस्य चाम आदिस तद्वृद्धम, तो 1173 है, तो 1173 से यहाँ अनुवृत्त उसका अनुवृत्त वो कूद के आ रहा है, बीच वाले सूत्र में होगा। मतलब 73 से यहाँ तक जंप मारा। हाँ, अयं न्यासकारस्य इदं समाधानम्। एको आ रहा है। किं करणीयं पश्यामः। परन्तु अन्यथापि तत्र समाधानं वक्तुं शक्यते। किमर्थं, कथमिति चेत् झलन्तता यदस्ति तत् बहिर्भूतप्रत्ययाश्रिता भवति, एवं वा? सन् प्रत्ययः झल्लन्तः कदा भवति? यदा अस्मात् आर्धधातुकः प्रत्ययः कश्चित् भवेत्, तदा एव झलन्तः भवति, एवं वा? इत्युक्ते बहिर्भूतप्रत्ययाश्रिता झलन्तता। झलादि इत्येवं तावत् सनाश्रिता अस्ति, झलादिता। सन् प्रत्ययः झलादिः, अस्य कृते तावत् सनेव आश्रिता, सन् प्रत्ययः एव आश्रिता भवति, अन्यः बहिर्भूतः प्रत्ययः न कश्चित्। अतः अन्तरङ्गत्वात् तावत् झलादि इति विशेषणमेव साधु इति। अन्यथापि व्याख्यातुं कथं कर्तुं शक्यते इति चेत्, उदाहरणार्थम् अत्र पश्यन्तु। चिचीषिता, चिचीषितुं, चिचीषितव्यम् इति उदाहरणानि अत्र उक्तानि खलु। चिचीषिता इत्यत्र इदानीं चिचीष इति धातुः पूर्वं सम्पादनीयं। चिचीष इति धातुः सम्पादितश्चेत् तस्मात् इडादितिर्च् प्रत्ययः भवति, एवं वा? इडादितिर्च् प्रत्यये परे धातोः अकारस्य लोपो भवति, अतो लोपः इति। लोपे जाते अयं सन् प्रत्ययः किद् भवति। कित् प्रत्यये कृते अत्र गुणनिषेधः भवति। अयं तु बहु दूरं गच्छति, एवं वा? अतः किं द्रष्टव्यमत्र इति चेत्, धातुकार्यं यदस्ति, प्रत्ययं धातुकार्यं यदस्ति तद् अन्तरङ्गं भवति। चिचीष इति सन्नन्तप्रक्रियाया वर्तते, सा प्रक्रिया अन्तरङ्गा वर्तते। अतः अन्तरङ्गाणि कार्याणि बलवत् भवन्ति। अतः अत्र चिचीष इति धातुसम्पादनवेलायामेव झलादि सन् अस्ति वा इति द्रष्टव्यम्। नो चेत् सनः कित्वं तु दूरे अस्ति। त्रिच् प्रत्यये कृते अकारलोपः, तदनन्तरं गुणनिषेधः, कित्वात् गुणनिषेधः। परन्तु वस्तुतः यदि पश्यामः, चिचीष इति धातुविषये, चिचीष इति यदा धातुर्भवति सन्नन्तः धातुः, अत्र सन् झलन्तः नास्ति इति कारणेन आदौ एव गुणे कृते चिचेष इति कृते, अनन्तरं कित्वेन किं साधितं भवति?
चिचीषादिषु किं भवति आदौ धातुत्वं संपादनीयम्। सन्नंत जो धातु बनता है वो ऐसा है सन धातु के बाद जो आर्ध धातु है, उसके परे रहते जो हम सन को नंद करते हैं, वो तो बहिरंग हो गया। अब जो सन को गुण का निषेध करना है, वो धातु कार्य होगा, वो अंतरंग। चिचीष ये जो धातु है, इडादिसृच आएगा, उसके परे रहते धातु में जो विकार करेंगे, जैसे गुण का निषेध, वो बहिरंग होगा। एवं च सन् प्रत्ययस्य कित्वेन किमिष्टम्? सन् प्रत्ययः यदा कित् भवति तदा सन् प्रत्ययात् पूर्वं यदस्ति धातुः ची इति, तस्य गुणाभावः इष्यते। सनः कित्वेन तदेव प्रार्थ्यते खलु। सन को कित करने का क्या प्रयोजन है? धातु में गुण का अभाव हो, यही ना चिचीष। इसमें अगर सन का जो कित्व है वो बहुत देर बाद होने वाला है, यानी इसके आगे हम आर्धातुक प्रत्यय लाएंगे, उसके परे रहते हम सन के आकार का लोप करेंगे, उसके बाद ये झलंत बनेगा, उसके परे रहते हम धातु के जो इकार है उसको गुणाभाव करेंगे, गुण का निषेध करेंगे। ये तो बहुत लंबा चला गया है ना। तो ये जो आर्धातुक प्रत्यय को आश्रय मानकर जो अतो लोपः से आकार का लोप जो कर रहे हैं, ये बहिर्भूत है, बहिरंग कार्य। उससे पहले ही अंतरंग कार्य गुण हो चुका होगा। उससे पहले धातु के बाद हम जब सन लाते हैं तभी ये गुण प्राप्त कर लेगा। तो आप इकोझल करने के बाद भी हम इसमें जो गुण है उसको रोक नहीं पाएंगे। तो सन जो झलंत ऐसे व्याख्यान करें तो कोई प्रयोजन नहीं है, क्योंकि तब तक गुण हो चुका है। बहिर्भूत आर्धधातुक प्रत्ययम् आश्रित्य आर्धधातुक प्रत्ययाश्रयः यः अतो लोपः, अतो लोपे कृते यदा सन् झलन्तः भवति तमाश्रित्य गुणनिषेधः इति यदस्ति तत्तु अत्यन्तं दूरं वर्तते, बहिर्भूतं वर्तते। आर्धधातुक प्रत्ययोत्पत्तेः प्रागेव सनमाश्रित्य अत्र गुणः पूर्वमेव भवति। जातस्य गुणस्य निषेधेन किं प्रयोजनम्? यः गुणः जातः वर्तते, यः इकारः एकाररूपेण परिवर्तितः भवति, तदनन्तरम् इदानीं गुणो नास्ति इति वचनेन किं साधितम्? एवं वा? एकादश्याम् अनेन भुक्तम्, इदानीं गत्वा अरे अद्य एकादशी वर्तते, भोजनं मा कुरु इति वचनस्य किं प्रयोजनम्? भुक्तवतः निषेधे किं प्रयोजनम्? अत्र भोजनप्रसङ्गे भोजननिषेधः प्रयोजनाय भवति, उपयोगाय भवति। भुक्तवतः यः भोजनं कृतवान् वर्तते, तस्य इदानीं गत्वा अद्य एकादशी वर्तते, भोजनं मा कुरु इति वचनस्य किं प्रयोजनं स्यात्? एवमेव सन् प्रत्यये कृते झटिति गुणप्रसङ्गः भवति, तत्र निषेधकं सूत्रमस्ति वा?
नास्ति। कुतः इति चेत् सन्नन्तधातु निष्पन्नात् सन्नन्तात् धातोः त्रिच् प्रत्ययः भवति, तस्मिन् परे सन् अकारलोपं वहति, तदनन्तरं झलन्तं भवति, तदनन्तरं गुणनिषेधः इति बहु दूरम्। अतः अन्तरङ्गत्वात् पूर्वं तावत् गुणनिषेधः स्यात्, बहिरङ्गः अलोपः अकारलोपः। अतः अन्तरङ्गत्वं साधनीयम् इति अस्ति इति कारणेन झलादिता साक्षात् सनाश्रिता वर्तते। अतः अन्तरङ्गत्वात् झल् इति आदिविशेषणमेव साधु इति कश्चन अपरः विचारः। न्यासकारस्तावत् सुलभं करोति, आदिः इति पदम् अनुवर्तयामः, तेन सर्वमिष्टं साधयामः इति। अन्यः कश्चित् दुर्लभमार्गः कथम् इति चेत् अप्रयोजकं भवति। सनन्तस्य झलन्तस्य सनः कित्वम् अकिञ्चित्करम् अप्रयोजकं भवति, अप्रयोजकत्वात् आदिविशेषणमेव भवति। सन् प्रत्ययः यदा झलन्तः भवति तदा कित् भवति इति वचनेन किमपि सिद्धं न भवति, इष्टं सिद्धं न भवति, अप्रयोजकमेव भवति। अतः अप्रयोजकत्वात् आदिविशेषणम् इति अपरं समाधानम्। अवगतं वा? भवतु। इदानीं सूत्रार्थः। इगन्तात् धातोः परः झलादिः सन् किद् भवति इति। इगन्तात् इकः इति धातोः इत्यस्य विशेषणम्, अतः तत्र तदन्तविशेषणम्। इगन्तात् धातोः परः झलादिः सन् किद् भवति। अवगतं वा? इगन्तात् धातोः इत्यत्र तावत् येन विधिस्तदन्तस्य इति अस्ति, सन् झल् इति अनयोर्मध्ये तावत् येन विधिस्तदन्तस्य इति नास्ति। अयं विशेषः। इगन्तात् धातोः इत्यत्र येन विधिस्तदन्तस्य अस्ति इति कारणेन इगन्तात् धातोः इति व्याख्यानं क्रियते, वृत्तिः क्रियते। झल् सन् अनयोर्मध्ये तावत् येन विधिस्तदन्तस्य इति नास्ति, अतः झलादिः सन् इति व्याख्यायते। इगन्तात् धातोः परः झलादिः सन् किद् भवति इति। को जलि इति चेत् कार्यं सुलभः भवेत् किल। सप्तमी जलिपरे न, जलिपरे धातुरेव कित् स्यात्, तदापि किमपि प्रयोजनं नास्ति। ओ अस्तु, अनेव कित् करणीयं, सनः वक्तव्यं, सः कित् भवति। सनिपरे इति चेत् धातुः कित् स्यात्। अस्तु अस्तु, तदा किमपि प्रयोजनं नास्ति। भवतु, उदाहरणानि पश्यामः। चिङ् इति धातोः सन् प्रत्यये कृते चिचीषति इति रूपम्। तुष्टूषति इति रूपं, ष्टुञ् स्तुतौ इति धातोः, ष्टुञ् इति न, ष्टुञ् इत्येव, तुष्टूषति इति। डुक्रीं करणे इति धातोः चिकीर्षति इति रूपम्। चिचीषति इति कथं भवति। ची धातोः चेतुमिच्छति इति सन्, ची सन् धातोः कर्मणः इति सूत्रेण सन् प्रत्ययः। अनन्तरं किं भवति। संयङ्गोः आर्धातुकस्य बलादेः प्राप्नोति, तस्य एकाचोपदेशे अनुदात्तात् इति इण् निषेधः भवति। ची सन्, अतः इडागमः यदा न भवति तदा झलादि सन् भवति। इडागमः यदा सन् प्रत्ययस्य न भवति तदा झलादि सन् भवति, नो चेत् सन् सदा झलादिरेव। अव्यभिचारात् झलादि सन् इति व्यवहर्तुं न शक्यते। परन्तु लोके कथम् अस्ति, क्वचित् इडादिः सन् भवति, क्वचित् अनिडादिः सन् भवति। यदा इडादिर्भवति तदा झलादित्वं नास्ति, यदा अनिडादिर्भवति तदा झलादित्वम् अस्ति। इत्युक्ते
यत्र यत्र धातुः अनिट् भवति, इगन्तः धातुः यदा अनिट् भवति तस्मात् परः विद्यमानः अनिडादिः सन्, इत्युक्ते जलादिः सन् स एव कित् स्यात्। ची सन् इति स्थिते इदानीम् इको झल् इति सूत्रेण सन् कित् भवति, कित्वात् गुणो न भवति, चे इति न भवति, तस्यैव द्विर्वचनं ची ची सन्। अग्रे किं भवति, चिचीष इति दीर्घः कथं भवति, अज्जनगमां सनि इति दीर्घः। अजन्तानाम् अङ्गानां जन अच् हन गम, अजन्तानां हन धातोः गम धातोश्च किं भवति, सन् प्रत्यये परे दीर्घो भवति इति। अयम् अजन्तः वर्तते वा, ची, तस्मात् परस्य सनि परतः अजन्तस्य अङ्गस्य दीर्घो भवति, चिचीष। चिचीष इति धातुः, अस्य धातुत्वात् लट् प्रत्ययः चिचीषति। तुष्टूषति धातुः किमत्र, तुष्टूषति इत्यत्र ष्टुय्। अस्य द्विर्वचनं यदा भवति तदा शकारस्य द्विर्वचनं नास्ति, आदेशप्रत्ययोः इति। क्षम्यतां हलादिशेषः इति टकारः न गच्छति, अपि तु शर्पूर्वाः खयः इति सूत्रेण टकारः शिष्यते, शर्वर्णः गच्छति, शकारः गच्छति, तकारः शिष्यते। तुष्टूषति, अत्रापि अज्जनगमां सनि इत्यनेन दीर्घः। अग्रे तू कैसा हुआ, ष्टू में ष्टू धातु शर्पूर्वा का टू का तकार कैसा हुआ, ष्टुत्वं षत्वं भवति, ओके, आदेशप्रत्ययोः इति। तत्वे कृते ष्टुनाष्टुः इति ष्टु। चिकीर्षति, अत्र कथं भवति, चिकीर्षति धातुः किं, डुक्रि, कर्तुमिच्छति चिकीर्षति। कृ सन् धातोः कर्मणः इति सन् प्रत्ययः, आर्धातुकस्य इड्बलादेः इति प्राप्ते एकाचुपदेशेन उदात्तात् इति इण् निषेधः। अग्रे इको झल् इति कित्वं, कित्वात् गुणाभावः, संज्ञङ्गोः इति। अग्रे कुहोश्चुः उरत् संयतः, संयत हलादिशेषः, हलादिशेषः अनन्तरं संयतः, हलादिशेषः संयतः। एवं चिकृ चिक्रु चिकृ सन्, इदानीम् अज्जनगमां सन् इति दीर्घः, चिकृ सन्। ऋत इद्धातोः इति सूत्रेण इकारादेशः। हलः किर् सन्, हलिच इति दीर्घः, हलिच गौरवतः दीर्घः हलिच, हलिच इति दीर्घः। चिकीर् स आदेशप्रत्ययोः, चिकीर्ष, चिकीर्ष इति धातुः, अस्मात् चिकीर्षति इति रूपम्। अवगतं वा? अत्र इको झल् इति सूत्रं किं करोति, सनः कित्वे कृते कृ धातोः गुणाभावं करोति, नो चेत् चिकर्षति इति रूपं स्यात्। किमिष्यते, चिकीर्षति इति रूपम् इष्यते, नो चेत् अत्र चिकर्षति इति अनिष्टं रूपं स्यात्, अतः इको झल्। अस्तु, इदानीं यदि अस्मिन् सूत्रे इक् इति पदं नास्ति, केवलं झलादि सन् कित् भवति इति वदामः, तदा किं स्यात्, पिपासति, तिष्ठासति इत्यादिष्वपि सन् कित् स्यात्। एवं वा? अत्र धातुः कः, पिपासति इत्यत्र आकारान्तः, आकारान्तः पानेकारान्तः पापाने इति धातोः सन् प्रत्यये कृते यदि अस्मिन् सूत्रे इकः इति पदं नास्ति, केवलं सन् अथवा झल् इति सूत्रमस्ति, झलादि सन् कित् भवति
धातोः परः झलादिः सन् कित् भवति इति सूत्रं तदा पिपासति इत्यत्रापि दोषः स्यात्। पिपासति इत्यत्रापि सन् प्रत्ययः कित् स्यात्। यदि झल् इति पदमेव नास्ति, केवलम् इगन्तात् धातोः परः सन् कित् भवति इति सूत्रार्थः, तदा शिशैषते इत्यत्रापि दोषः स्यात्। अत्रापि सन् कित् स्यात्, शिशैषते। पश्यामः किं किमस्ति इति। पिपासति इत्यत्र पापानि, पातुमिच्छति इति पिपासति। पाधातोः सन् प्रत्ययः आर्धातुकस्य डबलादेः इति प्राप्ते एकाचोपदेशेन दातव्ये निषेधः। पापा सन् इति द्विर्वचनं, ह्रस्वः तदनन्तरं सन्यतः इति इत्थम् अभ्यासस्य पीपास इति स्थितिः। इदानीम् इको झल् इति सूत्रेण, इको झल् इत्यस्मिन् सूत्रे इकः इति पदाभावे केवलं झल्, धातोः परः झलादिः सन् अस्ति वा अत्र? पा इति धातुः झलादि सन् अस्ति। यदि सन् कित् भवति तदा किं स्यात्? आतो लोप इति च इति आकारस्य लोपः भवति। लोपः यथा न स्यात् इति कृत्वा किं कृतं सूत्रकारेण इकः इति पदम् उपन्यस्तं। पिपासति तिष्ठासति। अत्र यद्यपि सन् झलादिः तथापि इकः परत्वाभावात्, इकः उत्तरं नास्ति, झलादि सन् इप्परः नास्ति इति कारणेन, इप्परकः नास्ति इति कारणेन कित्वं नास्ति। कित्वे हि सति किं स्यात्? आल्लोपः स्यात्। आतो लोप इति च इति आकारलोपः स्यात्। अवगतं वा? एवं तिष्ठासति। तिष्ठासति इत्यत्र धातुः कः? स्थागति निवृत्तौ। साधु। तिष्ठासति पिपासति। एवमेव शिशैषते। शिशैषते इत्यत्र शीङ् स्वप्ने इति धातुः। अस्मात् शयितुमिच्छति इति शिशैषते। धातुः किं? शी इति धातुः सन् प्रत्ययः, धातोः कर्मणः इति सन्। अनन्तरं शीङ् धातोः इडागमः भवति। शीङ् धातुः सेट् अस्ति, अतः शी इट् सन् आरुधातुकस्य इट् बलादेः इति इडागमः। इदानीम् इकः उत्तरस्य सन् कित् भवति इति सूत्रार्थः। झल् इति नास्ति, तदा किं स्यात्? इट् सन् अपि इडादिरपि सन् स्यात्, तदा गुणाभावः स्यात्। सन्यङ्गोः इति द्विर्वचनं शी शी इट् सन्। एवं स्थितिः अभ्यासे ह्रस्वः शिशी ईस इति स्थिते सार्वधातुकार्धधातुकयोः गुणः इष्यते, अयादेशोऽपि भवति। शिशे शिशय ईस शिशैष पूर्ववत्सनः इति आत्मनेपदं शिशैषते। अत्र यद्यपि धातुः इगन्तः, परं सन् झलादि नास्ति, तो झालादि इति झलादिर्नास्ति, अतः कित्वं न भवति। कित्वे कृते गुणाभावः स्यात्। शिशीषते इति स्यात्। किमिष्यते? शिशयीषते इति इष्यते। अवगतं वा? एतेन इको झल् इति सूत्रे एतानि उदाहरणानि, एतानि च प्रत्युदाहरणानि। अस्य अनन्तरम् इदं सूत्रं किमर्थम् आरब्धम् इति एका चर्चा चर्च्यते। तत्र श्लोककारिकापि वर्तते, बहु सुन्दरमस्ति। तस्य कृते इदानीम् अद्य समयाभावः, तावान् समयः नास्ति अवशिष्टः, अतः आगामिनि वर्गे तां कारिकां पठामः। किमर्थमिदमुच्यते इति कृत्वा तत्र श्लोककारिका वर्तते। इकः कित्वं गुणो मा भूत्, दीर्घारम्भात् कृते भवेत् इति तत्र श्लोककारिका वर्तते। पश्यामः। अत्र तावत् कक्षामिमं परिसमापयामः।